अस्याम ईपीजी पाठशालायां भवतां स्वागतम्। मम नाम डॉक्टर देवेंद्र प्रसाद मिश्रा। अहम श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य वेद विभागे सहायक आचार्योऽस्मि। अस्मिन् पाठे भवान् विशाषहि सूक्तोक्त पञ्चदश मन्त्राणां तत्रोपवर्णितानां विषयाणां च अध्ययनं करिष्यति। तौनिकीयाथर्वेदे विशाषहि सूक्तं वर्तते। भास्करप्रीत्यर्थं विशाषहि सूक्तस्य विनियोगः दरीदृश्यते। यः कामयेत् सर्वेषां नृणाम् उत्तमः स्यां सा सूर्याय अपूपं दद्यात्। मण्डलाकार निर्माणं कृत्वा सूर्याय अपूपं प्रयच्छेत् इत्यर्थः। तत्र सूर्यस्य पूजनस्य विधानं वर्तते। रक्तपुष्प अक्षतादिभिः सूर्यम् अर्चयेत्, सूर्यं पूजयेत्। तत्र षोडशोपचार पूजनस्य व्यवस्था वर्तते, तथा च पञ्चोपचारापि व्यवस्था दरीदृश्यते। गन्धाः पुष्पं धूपदीपं नैवेद्येति पञ्चकः पञ्चोपचारमाख्यातं पूजयेत् तत्त्वविदुधाः। अत्र सूक्ते अस्मिन् द्वादश आदित्या मध्ये परिगणितत्वात् इन्द्रस्यापि पूजनं वर्तते। सा इन्द्रः द्वादश आदित्यानां परिगणितत्वात् साक्षात् आदित्यः। अतः इन्द्रः साक्षात् आदित्यः वर्तते। इन्द्रस्य सूर्यस्य इन्द्ररूपेणापि अत्र पूजनं वर्तते। भास्करप्रीत्यर्थम् एव अस्य सूक्तस्य विनियोगः दरीदृश्यते। विशाषहि सूक्तस्य परिचयः। विशाषहि सूक्तम् अथर्वेदीयसौनिकीशाखायाः सप्तदशकाण्डस्य प्रथमोऽनुवाकः अस्ति। अस्य काण्डस्य ऋषिः ब्रह्मा, देवता आदित्यः, इन्द्रः, सूर्यश्च। अत्र त्रीणि सूक्तानि पठितानि सन्ति। अस्य विशाषहि अनुवाकस्य सलिलगणमध्ये पाठः विद्यते। उपनयनकर्मणि आचार्यः ब्रह्मचारिणो नाभिदेशे हस्तं संस्थाप्यामु मनुवाकं जपेत्। अपरञ्च उपनयनसंस्कारे आयुरभिवृद्ध्यर्थं माणवकः अनेनानुवाकेन त्रिकालमादित्यमुपतिष्ठते। अन्यच्च आदित्यग्रहणरूपाद्भूते काले तच्छान्त्यर्थं तथा यदा आदित्यं तमो गृह्णाति तदा अनेनानुवाकेनाज्यं जुह्यात्, अत्रापि विनियोगः। चन्द्रग्रहणरूपाद्भूते काले तच्छान्त्यर्थ मनेनानुवाकेनाज्यं जुह्यात्। आदित्यां श्रुततेजो धनायुष्कामस्य महाशान्तिकर्मणि अस्यानुवाकस्य विनियोगः दृश्यते। भास्करप्रीते आदित्यमण्डलदान विधौ अस्यानुवाकस्य मण्डलाकारापूपाभिमन्त्रणे विनियोगः दृश्यते। अस्य सूक्तस्य पाठेन धनायुष्य कीर्तिप्रभृतिगुणानां वृद्धिर्जायते। दिने दिने अभ्युत्थानं च भूयात्। पठनीयोऽयम् अनुवाकः, चिन्तनीयो अयम् अनुवाकः, अध्येतव्यो अयम् अनुवाकश्च। विशाषहि सूक्तस्य महत्त्वं, दार्शनिकविचारधाराश्च। सूक्तेऽस्मिन् सामर्थ्यशालिन मिन्द्रमावाह्य दीर्घायुकामनायैः विविधाः प्रार्थनाः सन्ति। इन्द्र एव इन्द्रविष्णुसूर्य अग्निप्रभृतिदेवानां रूपेण स्तुतः विद्यते। समवयस्कानां जनानां मध्ये प्रियं भूयासम्, एतदर्थमपि प्रार्थना विद्यते। विद्वेषिणां मनुष्याणां शत्रूणां वा वशे मा भूयासम्, एतादृशी वाञ्छापि सूक्तेऽस्मिन् दृश्यते। तेजस्विताः समागच्छतु, तेजस्विताः समागच्छन्तु, भाग्यशालिनाः जनाः भवन्तु, एतदर्थमपि प्रार्थना दृश्यते। ओषधीनां सारं सम्प्राप्य पृथ्वीलोकस्य द्विलोकस्य च सुखानि प्राप्तानि भवेयुः, अत्र वाञ्छाः प्रकटिताः दृश्यते। इन्द्ररूपसूर्यः कुत्रापि
विष्णुरूप सूर्य अभीष्टानाम फलानाम दाता दृश्यते, सूर्यस्य तेजः प्रकाशं वा स्वर्गे भूलोके पाताल लोकेपि दृश्यते। विभिन्नानां पुण्यानां फलानां च दाता सूर्येव, अतः ज्योतिष्टोमादि यज्ञाः सूर्यदेवस्य तृप्तये एव विहिता सन्ति। आध्यात्मिकं महत्त्वम् असति प्राकृते जगति सत् चेतनत्वं विद्यते, चेतनत्वादेव संसारः उत्पन्नम् अभवत्, एषु तत्त्वेषु वर्तमान मेतत् जगत् दृश्यते। विष्णुरूपाय सूर्याय प्रार्थना विद्यते यत् मरणानन्तरं परमे व्योमनि जीवानां स्थापन ममृत रसपानञ्च भवेत् इति कामना वर्तते। लौकिक वैदिक क्रियाकलापानां संपादनं विधाय धन्यो भवेत् इति। विशासहि सूक्तोक्त पञ्चदश मन्त्राणां पाठः। विशासहिं सहमानम् इति प्रथम मन्त्रस्य पाठः। हरिः ओं मा विशासहिं सहमानं सासहानं सहीयांसं सहमानं सहोजितं स्वर्जितं गोजितं सन्धनाजितं मा ईड्यं नाम व इन्द्रमायुह्मान् भूयासं मा। पदपाठः। वि असहिं सहमानं ससहानं सहीयांसं सहमानं सहः अजितं स्वहाजितं गोजितं सन्धनजितं ईड्यं मा नामह्वे इन्द्रम् आयुह्मान् भूयासं मा। इड्यं स्तुतियोग्यं सर्वैः प्राणिभिः प्रार्थनीयं विशासहिं शत्रूणां विनाशयितारं सहमानं सहनशीलं सहनशीलस्वभावयुक्तं सासहानं शत्रुसंहारणे प्रसिद्धं सहीयांसं शत्रुजनानां विनाशे समर्थं सहोजितं शत्रूणां बलानि अपहर्तारं स्वर्जितं स्वर्गस्य स्वर्गलोकस्य जेतारं विजयप्राप्तकर्तारं गोजितं शत्रूणां गोरूपधनानां जेतारं मेघानां अधिपतिं वा सहजितं बहुविधधनानां सहैव जेतारं एतादृशेन गुणेन युक्तं इन्द्रं इन्द्रदेवं देवराजं पूर्वोक्तगुणविशिष्टस्य इन्द्रस्य आह्वाने आह्वानकर्मणि भक्तिभावेन परितुष्टस्य इन्द्रशब्दवाच्यस्य भगवतः सूर्यस्य कृपया प्रसादात् वा आयुष्मान् दीर्घायुः सत्संवत्सरपर्यन्तजीवनधारणं कर्तारं भवेयम्। आयुष्कामस्य पुरुषस्य कृते सूर्योपस्थानं आवश्यकं वर्तते। एतदभिलक्ष्यैव एतत् सूक्तम् अथर्वेदे पठितमस्ति इति भावः। विशासहिं सहमानम् इति द्वितीयमन्त्रस्य पाठः। विशासहिं सहमानं सासहानं सहीयांसं मा सहमानं सहोजितं स्वर्जितं गोजितं सन्धनाजितं मा ईड्यं नाम व इन्द्रं प्रियो देवानां भूयासं मा। पदपाठः। वि ससहिं सहमानं ससहानं सहीयांसं सहमानं सहजितं स्वहाजितं गोजितं सन्धनजितं मा ईड्यं नामह्वे इन्द्रं प्रियः देवानां मा भूयासं मा। इद्यं स्तुतियोग्यं सर्वैः प्राणिभिः प्रार्थनीयं
विषा सहिम शत्रुणाम विनाशयितारम सहमानम सहनशीलम सहनशील स्वभावयुक्तम साहसहानम शत्रु संहारणे प्रसिद्धम सहीयानम शत्रुजनानां विनाशने समर्थम सहोजितम शत्रुणाम बलानि अपहर्तारम स्वर्जितम स्वर्गस्य स्वर्गलोकस्य विजेतारम सर्वत्र विजयकर्तारम गोजितम पृथिव्याः विजयकर्तारम गोरूपधनस्य जेतारम मेघानामधिपतिम वा संधनाजितम बहुविधधनानां सहैव जेतारम एतादृशेन गुणेन युक्तम इंद्रम इंद्रदेवम देवराजम प्रार्थयामहे इंद्रसदृशं सूर्यदेवं प्रार्थयामहे इंद्रस्य प्रियं प्रीतिभाजनं भूयासं भवेयम् इंद्रं प्रार्थयामहे यत् सूर्यकृपया देवानां इंद्रादीनां प्रियो प्रीतिकरं भूयासं भवेयम् इंद्रकृपया वयम् इंद्रादिदेवानां प्रीतिभाजनं प्रजानां मध्ये प्रियं प्रीतिकरं भूयासं एतदर्थम् इंद्रं प्रार्थयामहे हरि ओम विशासहिं सहमानं सासहानं सहीयान् सम्मा सहमानं सहोजितं स्वर्जितं गोजितं संधनाजितं मा इद्यं नामह्व इन्द्रप्रियः प्रयानाम भूयासम्मां पदपाठः विससहिं सहमानं ससहानं सहियां सम सहमानं सहः अजितं स्वाजितं गोजितं संधनजितं इद्यं नामह्वे इन्द्रं प्रियः प्रजानां मा भूयासं माम् इद्यं स्तुतियोग्यं सर्वैः प्राणिभिः प्रार्थनीयं विशासहिं शत्रूणां विनाशकर्तारं सहमानं सहनशीलं सहनशीलस्वभावयुक्तं साहसहानं शत्रुसंहारणे प्रसिद्धं सहीयांसं शत्रुजनानां विनाशने समर्थं अतिशयेन सोढारं सहोजितं शत्रूणां बलानि अपहर्तारं स्वर्जितं स्वर्गस्य स्वर्गलोकस्य जेतारं विजय प्राप्त कर्तारं गोजितं पृथिव्यां विजयकर्तारं गवां गणानां विजयकर्तारं शत्रूणां गोरूपधनानां जेतारं मेघानामधिपतिं सधनजितं स्वर्ण रजत रत्न प्रभृति बहुविध धनानां जेतारं एतादृशेन गुणेन युक्तं परिपूर्णं इन्द्रं इन्द्रदेवस्य वा आह्वान कर्मणि प्रवित्तो भवेयम् इंद्र रूप सूर्यस्य प्रसादात् पुत्रादयः भृत्य प्रभृतयः जनानां प्रियो पूजयितुं योग्या भूयासं भवेयम् ओम विशासहिं सहमानं सासहानं सहीयान् सम्मा सहमानं सहोजितं स्वर्जितं गोजितं संधनाजितं इद्यं नामह्व इन्द्रं प्रियः पशूनां भूयासम्मां पदपाठः विससहिं सहमानं मा ससहानं सहीयांसं सहमानं सह अजितं स्वाजितं गोजितं संधनजितं इद्यं नामह्वे प्रियः पशूनां भूयासं माम् इद्यं स्तुतियोग्यं सर्वैः प्राणिभिः प्रार्थनीयं विशासहिं शत्रूणां विनाशकर्तारं सहमानं सहनशीलं सहनशीलस्वभावयुक्तं साहसहानं
शत्रुसंहारणे प्रसिद्धं सहीयानं शत्रुजनानां विनाशने समर्थं अतिशयेन सोढारं सहोजितं शत्रूणां बलानि सामर्थ्यं अपहर्तारं स्वर्जितं स्वर्गस्य स्वर्गलोकस्य विजयितारं गोजितं पृथिव्यां विजयकर्तारं गवां गणानां जेतारं शत्रूणां गोरूपधनानां जेतारं मेघानामधिपतिं सधनजितं स्वर्णरजतरत्नप्रवृतिबहुविधधनानां जेतारं एतादृशेन गुणेन युक्तं परिपूर्णम् इन्द्रम् इन्द्रसदृश पराक्रमशील सूर्यं वा आह्वानकर्मणि प्रवृत्तं भवेयम्। इन्द्ररूप सूर्यस्य प्रसादात् प्रजा समृद्धियुक्तं पशूनां पशुरूपधनस्य समृद्धिं प्राप्य तैः सर्वैः सम्पन्नः स्वसमानेषु जनेषु श्रेष्ठभावं श्रेष्ठतां भूयासं प्राप्नुयां भवेयम्। ॐ विशासहिं सहमानं सासहानं सहीयांसं वा सहमानं सहोजितं स्वर्जितं गोजितं सन्धनाजितं वा ईड्यं नामह्वैन्द्रं प्रियः समानानां भूयासं माम्। पदपाठः विससहिं सहमानं ससहानं सहीयांसं सहमानं सहाजितं स्वाजितं गोजितं सन्धनजितं ईड्यं नामह्व्ये इन्द्रं प्रियः समानानां भूयासं माम्। ईड्यं स्तुतियोग्यं सर्वैः प्राणिभिः प्रार्थनीयं विशासहिं शत्रूणां विनाशयितारं सहमानं सहनशीलं सहनशीलस्वभावयुक्तं सासहानं शत्रुसंहारणे प्रसिद्धं महीयांसं शत्रुजनानां विनाशने समर्थं सहोजितं शत्रूणां बलानि अपहर्तारं स्वर्जितं स्वर्गस्य स्वर्गलोकस्य जेतारं विजयप्राप्तकर्तारं गोजितं शत्रुजनानां गोरूपधनस्य जेतारं मेघानामधिपतिं वा सधनजितं बहुविधधनां सहैव जेतारं एतादृशं सामर्थ्ययुक्तं इन्द्रं इन्द्रदेवं देवराजं वा आह्वाने आह्वानकर्मणि भक्तिभावेन परितुष्टस्य इन्द्रशब्दवाच्यस्य भगवतः सूर्यस्य कृपया प्रसादात् समानानां समानसदृशानां जनानां मध्ये प्रियं प्रीतिकरं श्रेष्ठं वा भूयासं भवेयम्। उदुह्युदिः सूर्यवर्चसामाभ्युदिः द्विषंश्च मह्यं रद्यतु माचाहं द्विषते रथं तवेद विष्णो बहुधा वीर्याणि त्वं नः प्रीणीहि पशुभिर्वेश्वरूपैः सुधायां मा देहि परमे व्योमन्ना। हे भगवन् सूर्य उत इहि उदयं प्राप्नुहि यथा जगत् प्रकाशपूर्णो भवेत् उद इहि उदयं प्राप्नुहि अभ्यासे भूयान् समर्थं मन्यन्ते वर्चसा स्वकीय तेजसा प्रकाशेन वा अभि उदिहि निहारं विनाश्य उदयं प्राप्नुहि सूर्य उदिते सति जगत् प्रकाश्यते मा अभ्युदिहि उपासकस्य स्वरूपकृते सति प्रयोजनलाभं मिलिष्यति। अतः माम् अभ्युदिहि मदर्थं सुखं देहि द्विषं द्वेष्कर्तारः शत्रवः मम मह्यं मम वशेरभ्यतु भूयात् मम शत्रवः मदाधीनाः भवन्तु एवम् अहं च शत्रुवशे कदापि नहि भूयासं शत्रुवशे कदापि अहं नहि स्याम् एतादृशं बलं
मह्यम देहि विष्णो इति हे विष्णु हे विष्णु रूपादित्य ते तवैव वीर्याणि पराक्रमानि बहुरूपाणि सन्ति अन्यस्य देवस्य पार्श्वे नहि अस्ति त्वं विष्णु विष्णु सदृशः पराक्रमशीलः तव वीर्याणि बहुविधानि सन्ति अतः त्वं न अस्मान् विश्वरूपैः नानाविध प्राणि रूपैः प्रीणिहि पूरय अस्माकं मनोरथान् पूरयतु पशु पक्षी गो महिष्य जाविकरि तुरगोष्ठादि लक्षणैः पशुभिः प्रीणिहि पूरय मयि देहावसाने परमे व्योमनि उत्कृष्टे स्वर्गे अमृते जरामरण शोकादि रहिते लोके सुधायाम अमृतेन मरण धर्म रहिते लोके माम आधेहि स्थापय प्रापय उदिश युधिः सूर्येति सप्तम मंत्रस्य पाठः ओम उदिश युधिः सूर्य वर्चसामाभ्युधिः यांश्च पश्यामि यांश्च नते सुमा सुमतिकृधे तवेद विष्णो बहुधा वीर्याणि त्वं नः प्रीणीहि पशुभिर्विश्वरूपैः सुधायामादेहि परमेभ्यो मन्नाम् हे सूर्य उद इहि उदयं प्राप्नुहि त्वयि उदिते सति लोके प्रकाशं जायते मां यजमानं वर्षा स्वतेजसा प्रकाशेण वा मां अभ्युदिहि मां भाग्यशालिनं विधेहि स्वाभिमत प्राप्तिलक्षण प्रयोजन सद्भावात् मम द्विषं मम सह द्वेषकारिणं जनं शत्रुं मम वशं कुरु अहं शत्रुवशं मा भवेयं शत्रोराधीनमहं नहि स्याम हे विष्णु विष्णुस्वरूप आदित्यः ते तव वीर्याणि पौरुषाणि वीरतया पूर्णानि कर्माणि बहूनि सन्ति यांश्च यानि रूपाणि पश्यामि यानि नहि पश्यामि तानि सर्वाणि मा मयि सुमतिं सुमतौ कृधिं कुरु मयि सुमत आयातु शत्रवोऽपि मयि वशे भूयासु ममानुसरणं कुर्युः शत्रूणामनुसरणमहं नहि कुर्याम त्वं विष्णुं नः अस्माकं विश्वरूपैः नानाविधैः बहुप्रकारैः पशुभिः गोमहिषादि पशुभिः प्रीणीहि पूरय मां समिद्धं कुरु व्योमनि वैकुण्ठलोके सुधायां अमृतरूपे ब्रह्मणि मां यजमानं देहि स्थापयति भावः त्वं विष्णो मतिं विश्वजन्यां सुमतिं समत्वं समत्वभावं आराधनं प्रार्थनां अच्युतस्य विष्णोः कुर्महे सर्वेषां जीवानां कृते सद्बुद्धिमं पार्श्वे आगच्छतु शत्रुजनाः ममोपरि प्रभावं मा कुर्वन्तु श्रेष्ठैः विचारैः मां प्रेरयतु इति मा त्वादवहन् सलिले इति अष्टम मंत्रस्य पाठः मा त्वादवहन् सलिले अप्सुन्तर्वे पाशिन उपतिष्ठन्यत्र हित्वा षष्ठीं दिवमारुक्ष एतां सनो मृड सुमतौ ते श्याम तवेद विष्णो बहुधा वीर्याणि त्वं नः प्रीणीहि पशुभिर्विश्वरूपैः सुधायां मा देहि परमे व्योमन्नाम् हे इन्द्रदेव परमेश्वर स्वरूप सूर्यदेव त्वं अस्माकं महते अत्यन्तोन्नत रूपाय सौभाग्याय सौभगाय अदब्देभिः हिंसारहितै क्रियादिभिर्वा परिविश्वतः सर्वतः पाहि रक्ष रक्षां कुरु अक्तुभिः रात्रिभिः रात्र्युपलक्षितैर्बहुभिर्दिवसैः परिपाहि सर्वतो भावेन अस्मान् रक्ष तव भवता वीर्याणि वीरतापूर्वकानि कार्याणि तव महात्मनः अदब्धेभिः व्याधिसर्पाग्नितस्करादि जनितहिंसारहितैः कर्तव्यैः अक्तुभिः रात्रिभिः दुःखदरात्रिभिः पाहि सर्वतो रक्ष
त्वं भवान् विश्वरूपैः नाना आकृतिभिः पशुभिः घातक तस्करादि हिंसक पशुभिः प्रीणीहि। रात्रि सुरक्षार्थं प्रार्थयामि सुधायै अमृत रूपाय सुधायै मा माम परमात्मने देहि स्थापय। या परमात्मा व्योम्नि आकाशे स्वर्गे वैकुंठे वा निवसति। त्वं न इन्द्र महते इति नवम मंत्रस्य पाठः। ओम त्वं न इन्द्र महते सौभगायादब्धेभिः परिपाह्यक्तुभिस्तवेद विष्णो बहुधा वीर्याणि। त्वं नः प्रीणीः पशुभिर्विश्वरूपैः सुधायामादेहि परमे व्योमन्ना। हे इन्द्ररूप भगवान सूर्य शिवाभिः मंगलकारिभिः ऊतिभिः रक्षाभिः सर्वतोभावेन रक्षकैः सम सुखस्य तमः दाता दिवः अन्तरिक्षस्य त्रिदिवं स्वर्गलोकम् आरोहन् गच्छामि। किमर्थं सोम पीतये सोमरसपानाय स्वस्तये महते कल्याणाय गृणानः स्तुतिं कुर्वन्तः। तव भवतः बहु प्रीतिकारकं धाम लोकं वर्तते तत्र गमनाय स्तुतिं कुर्मः। हे विष्णु विष्णुरूप सूर्य बहुधा बहु प्रकारैः तव वीर्याणि वीरतापूर्वक कर्तव्यानि। त्वं विश्वरूपैः बहु प्रकारकैः रूपैः आकृतिभिर्वा पशुभिः पशुरूपधनाय प्रीणीहि परिपूरय। त्वमस्मान् तथा परमे उत्कृष्टे लोके व्योमनि वैकुंठे चा अस्मान् परिपाहि विश्वम्। अस्माकं सुधायैः परमे उत्कृष्टे व्योमनि लोके स्थापय। अमृताय हेतु उत्तमे लोके परिपाहि अस्मान् गमय। ॐ त्वन इन्द्रातिभिः शिवाभिः संतमो भव आरोहं श्रीदिवं दिवगणाः सोमपीतये प्रियधामा स्वस्तये तवेद विष्णो बहुधा वीर्याणि। त्वं नः प्रीणीः पशुभिर्विश्वरूपैः सुधायां मा देहि परमे व्योमन्ना। हे इंद्र इंद्र स्वरूप भगवन सूर्य त्वा त्वं शिवाभिः कल्याणकारिभिः उतिभिः रक्षाभिः त्वं संतमो सुखस्य दाता भव। दिवः द्विलोक रूप अंतरिक्ष लोकस्य त्रिदिवस्य वैकुंठ लोकस्य च दाता भव। हे विष्णु विष्णु रूप आदित्य तव इत तुभ्यं गृणानः स्तुतिं कुर्मः स्वस्तये कल्याणाय सोमरसपानाय स्वप्रिय धामानि अस्मान् गमय। हे विष्णु सूर्य तव बहुधा बहु प्रकारकैः वीर्याणि वीरतापूर्वक कर्माणि सन्ति। त्वं भवान् विश्वरूपैः नाना प्रकारकैः जीव विशेषैः नास्मान् प्रीणीहि पूरय संपन्नं कुरु। सुधायै अरूप रूप विष्णु प्राप्तये मा अस्मान् यजमानान् परमे उत्कृष्टे लोके व्योमन् वैकुंठे धेहि गमय प्रापय तत्र स्थापय इत्यर्थः। ओम त्वं त्रितं त्वं परियेष्युत्सं सहस्रधारं विततं स्वर्विधं तवेद विष्णो बहुधा वीर्याणि। त्वं नः प्रीणीः पशुभिर्विश्वरूपैः सुधायां मा देहि परमे व्योमन्ना। हे इन्द्ररूप भगवन् सूर्य त्वं भवान् त्रितं विस्तृतं अंतरिक्षं पर्येषि व्याप्नोषि यद्वा उदकं व्याप्नोषि जलनिस्यन्दं धाराभिर्मेघं व्याप्नोषि। सहस्रसंख्याकधारभिः युक्तं उत्सं वर्तते। एते विदथो यज्ञस्य औषधि वनस्पतीनां वर्धनेन यज्ञसाधनभूतत्वात्
विदथमस्ति। जद्वा विदथः ज्ञानं स्वः स्वर्गं विदथ ज्ञानं यज्ञस्य प्रतिमूर्तिः वर्तते। हे विष्णुरूप सूर्य, तव बहुधा बहुप्रकाराणि वीर्याणि पराक्रमकर्माणि सन्ति। त्वं विश्वरूपैः बहुप्रकारकैः गोमहिष प्रभृति पशुभिः नः अस्मान् प्रीणीः। पूरय समृद्धं कुरु सुधायाः अमृतरूप परमात्मानं प्राप्तये परमे श्रेष्ठाय व्योमन आकाशे वैकुंठे वा प्रापय। विषय संग्रह। अस्मिन् पाठे भवान विशासहि सूक्तस्य आदितः पञ्चदश मन्त्राणाम् अध्ययनं कृतं। तत्र विशासहि सूक्ते वर्णितानां विषयानां अध्ययनं, विशासहि शब्दस्य अर्थः विशासहिं शत्रूणां विनाशार्थम्, अस्य सूत्रस्य विनियोगः तथा च सूर्यप्रीत्यर्थम् अस्य मन्त्रस्य अस्य विशासहि सूक्तस्य विनियोगः दरीदृश्यते। सूक्तेऽस्मिन् सूर्यनारायणस्य महत्त्वं वर्तते। सूर्यात्मा जगतस्तस्थुखश्च तथा च तत्र सूर्यपूजनस्य व्यवस्थापि दृश्यते। यः कामयेत् सर्वेषां मनुष्याणाम् उत्तमः स्याम् सा सूर्याय अपूपं दद्यात्। रक्ताक्षतैः रक्तपुष्पैश्च सूर्यम् अर्चयेत्। अस्मिन् पाठे भवान् विशासहि सूक्तस्य पञ्चदशमन्त्राणां तत्रोपवर्णितानां विषयाणाम् ऐहिक आमुष्मिक लौकिक फलप्रदातॄणां विषयाणां च अध्ययनं कृतम्। अग्रिमे पाठे भवान् विशासहि सूक्तस्य अवशिष्टमन्त्राणाम् अध्ययनं करिष्यन्ति। अग्रिमे पाठे भवन्तः विशासहि सूक्तस्य अवशिष्ट पञ्चदशमन्त्राणाम् अध्ययनं करिष्यन्ति। धन्यवादः।